रउआ उठू ना, रउआ उठू ना, माथा में बांधू गमछा। आओ आओ बउआ आओ, बैठ अथी से बैठ। अथी से बैठ। एगो ऊँट कुछो होई तो ओकरे उठाना तो उतरे में बनतो। मछिया उछिया होखै चाहे कुछो होखै। ठीक से बैठ, ठीक से मछिया मार के ठीक से बैठ। आ घुस के बैठल जाओ। हाँ, यही यही आड़ी होके यही होके। हाँ। हरिओम लाइन दे बउआ। हरिओम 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 हरिओम। हाँ, एक हाथ रखल जाओ तनी, दाहिना हाथ एकरा के ऊपर बढ़ा के रखोगे ऊपर से। हरि ओम नमामि समीशान निर्वाण रूपम नभुद्रापतर ब्रह्म वेदा स्वरूपम निराकारमोकारानतोऽहं कृपालये सर्वेषां सर्वदेवानां सर्वेषां सर्वदेवीनां प्रियन्तां वरदो भव। गङ्गे च जमुने चैव गोदावरी नर्मदे सरस्वती सिन्धु कावेरी जलेऽस्मिन् सन्निधं कुरु। ॐ केशवाय नमो नमः, गोविन्दाय नमो नमः, माधवाय नमो नमः, नारायणाभ्यो नमो लक्ष्मीनारायणाय नमः। हाथ में जल। हरि ओम पवित्रः पवित्रो वा सर्वावस्थां गतो विवाह जास्मरेत पुण्डरीकाक्षं सदाहिताभ्यर्नमः। पुण्डरीकाक्षः पुनातु मां गंगा विष्णु हरे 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 जय पछिटा जाए। गंगा ऐसे पीछे हाथ करे के ब्रह्माख्या सहस्राणि रुद्राख्या सदानि च विष्णु स्मरण मात्रेण शिखा बंधनं करोम्यहम्। पादुके सीताराम सीताराम दुनुगते। हरि ओम भर्भव स्वः तस्कः विपुरवरण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम गायत्री देव्यै नमो नमः, आधार सत्याय नमो नमः, पृथ्वी देव्यै नमो नमः, कमलायासनाय नमो नमः। जमीन पर ऐसे हाथ।